सहस्राणि नमस्कारः। दशमकक्ष्यायाः मणिकासंस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं प्रथमपाठस्य तृतीयाभ्यासस्य द्वितीयभागं पठामः। ध्यानेन शृणुता। यदि विसर्गस्य स्थाने ऋ इति आदेशः करणीयः तर्हि विसर्गात् पूर्वम् अ इति अथवा आ इति स्वरः न भवेत्। अन्ये स्वराः भवितुमर्हन्ति। इत्युक्ते अकारभिन्नाः अथवा आकारभिन्नाः स्वराः विसर्गात् पूर्वं भवेयुः। अधुना विसर्गात् परे किं किं भवेत् इत्यपि विचारयामः। विसर्गात् परे यः कोऽपि स्वरः भवितुमर्हति अथवा कस्यापि वर्गस्य तृतीयः वर्णः भवेत् अथवा कस्यापि वर्गस्य चतुर्थः वर्णः भवेत् अथवा कस्यापि वर्गस्य पञ्चमः वर्णः भवेत् अथवा य ऋ ल व इति एतेषु यः कोऽपि अन्तस्थः वर्णः भवेत् अथवा ह इति वर्णः भवेत्। अधुना अधोलिखितेषु पदेषु विसर्गात् पूर्वं यत्र अकारः नास्ति अथवा आकारः नास्ति तत्र शुद्धम् इति चिह्नं स्थापयत। गोपः अत्र विसर्गात् पूर्वम् अकारः अस्ति, अतः कोष्ठके इति अशुद्धं चिह्नं स्थापयामः। लताः अत्र विसर्गात् पूर्वम् आकारः अस्ति, अतः अत्रापि कोष्ठके इति अशुद्धं चिह्नं स्थापयामः। महिषीः अत्र विसर्गात् पूर्वम् ई इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति, अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः। मुनिः अत्र विसर्गात् पूर्वम् इ इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति, अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः। एतैः अत्र विसर्गात् पूर्वम् ऐ इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति, अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः। सूर्यः अत्र तु विसर्गात् पूर्वम् अ इति स्वरः अस्ति, अतः कोष्ठके इति अशुद्धं चिह्नं स्थापयामः। रामैः अत्र विसर्गात् पूर्वम् ऐ इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति, अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः। पत्युः अत्र विसर्गात् पूर्वम् उ इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति, अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः। ताः अत्र तु विसर्गात् पूर्वम् आ इति स्वरः अस्ति, अतः कोष्ठके इति अशुद्धं चिह्नं स्थापयामः। धेनुः अत्र विसर्गात् पूर्वम् उ इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति, अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः। धेन्वाः अत्र विसर्गात् पूर्वम् आ इति स्वरः अस्ति, अतः कोष्ठके इति अशुद्धं चिह्नं स्थापयामः। लतायाः अत्र विसर्गात् पूर्वम् आ इति स्वरः अस्ति, अतः कोष्ठके इति अशुद्धं चिह्नं स्थापयामः। कर्मणः अत्र विसर्गात् पूर्वम् अ इति स्वरः अस्ति, अतः कोष्ठके अशुद्धम् इति चिह्नं स्थापयामः। धेनुभिः अत्र विसर्गात् पूर्वम् इ इति अकारभिन्नः आकारभिन्नः च स्वरः अस्ति, अतः कोष्ठके इति शुद्धं चिह्नं स्थापयामः।
अधुना उपरि उक्तान् नियमान् स्मृत्वा अधोलिखितेषु पदेषु सन्धिं कुरुत। महिषीः इति इत्यत्र विसर्गात् पूर्वं न तु अकारः अस्ति न च आकारः अस्ति। अत्र तु विसर्गात् पूर्वं ईकारः अस्ति। विसर्गात् परे इ इति स्वरः अपि अस्ति। अतः विसर्गस्य स्थाने ऋ इति आदेशः भवति। महिषीर् इति स्थितिः भवति। ऋ इ इति अनयोः संयोगेन महिषीरिति इति सन्धिः भवति। मुनिः गच्छति इत्यत्र विसर्गात् पूर्वम् इकारः अस्ति। विसर्गात् परे कवर्गस्य तृतीयः वर्णः ग इति अस्ति। अतः विसर्गस्य स्थाने ऋ इति वर्णः भवति। मुनिर्गच्छति इति स्थितिः भवति। संयोगेन ऋ वर्णः ग वर्णस्य उपरि गत्वा तिष्ठति। मुनिर्गच्छति इति सन्धिः भवति। तैः भक्ष्यते इत्यत्र विसर्गात् पूर्वम् अकारः अस्ति वा? अकारः नास्ति खलु? आकारः अस्ति वा? नैव। आकारः अपि विसर्गात् पूर्वं नास्ति। विसर्गात् पूर्वम् अकारभिन्नः आकारभिन्नः च ऐ इति स्वरः अस्ति। विसर्गात् परे कः वर्णः अस्ति? विसर्गात् परे पवर्गस्य चतुर्थः वर्णः भ इति अस्ति। तर्हि विसर्गस्य स्थाने ऋ इति आदेशः भवति वा? सत्यं भवति। कथं ऋ इति आदेशः भवति? यदि विसर्गात् परे कस्यापि वर्गस्य चतुर्थः वर्णः भवति तर्हि विसर्गस्य स्थाने ऋ इति आदेशः भवति इति नियमः अस्ति खलु? उत्तमम्। तर्हि का स्थितिः भवति? तैर्भक्ष्यते इति स्थितिः भवति। संयोगेन तैर्भक्ष्यते इति सन्धिः भवति। धेनुः धावति इत्यत्र विसर्गात् पूर्वम् उकारः अस्ति। विसर्गात् परे तवर्गस्य चतुर्थः वर्णः ध इति अस्ति। अतः विसर्गस्य स्थाने ऋ इति वर्णः आगच्छति। धेनुर्धावति इति भवति। संयोगेन धेनुर्धावति इति सन्धिः भवति। एतैः नम्यते इत्यत्र विसर्गात् पूर्वम् अकारः नास्ति, आकारः अपि नास्ति। विसर्गात् पूर्वम् ऐ इति स्वरः अस्ति। विसर्गात् परे तवर्गस्य पञ्चमः वर्णः न इति अस्ति। अतः विसर्गस्य स्थाने ऋ इति वर्णः आगच्छति। एतैर्नम्यते इति भवति। संयोगेन ऋ वर्णः नकारस्य उपरि तिष्ठति। एतैर्नम्यते इति सन्धिः भवति। जनैः गम्यते इत्यत्र विसर्गात् पूर्वम् ऐ इति स्वरः अस्ति। विसर्गात् परे कवर्गस्य तृतीयः वर्णः ग इति अस्ति। अतः विसर्गस्य स्थाने ऋ इति वर्णः आगच्छति। जनैर्गम्यते इति भवति। मेलनेन जनैर्गम्यते इति सन्धिः भवति। पत्युः गृहम् इत्यत्र विसर्गात् पूर्वम् उ इति स्वरः अस्ति। विसर्गात् परे कवर्गस्य तृतीयः वर्णः ग इति अस्ति। अतः विसर्गस्य स्थाने ऋ इति वर्णः आगच्छति। पत्युर्गृहम् इति भवति। मेलनेन पत्युर्गृहम् इति सन्धिः भवति। धेनुभिः आगतम् इत्यत्र विसर्गात् पूर्वम् इ इति स्वरः अस्ति। विसर्गात् परे आ इति स्वरः अस्ति। अतः विसर्गस्य स्थाने ऋ इति वर्णः आगच्छति। धेनुभिरागतम् इति भवति। मेलनेन धेनुभिरागतम् इति सन्धिः भवति। उत्तमम्। अधुना अधोलिखितयोः पदयोः सन्धिं कुरुत।
पुनः अत्र। ध्यानेन शृणुता। अव्ययानां कृते केचन नियमाः स्मर्तव्याः। पुनः इति अव्ययं भवति। यद्यपि अत्र विसर्गात् पूर्वम् अकारः अस्ति, तथापि अत्र विसर्गस्य स्थाने रुवर्णः एव भवति। एषः नियमः अव्ययस्य कृते एव भवति। अव्ययस्य विसर्गात् परे अधोलिखितेषु कश्चन वर्णः भवेत्। विसर्गात् परे यः कोऽपि स्वरः भवितुमर्हति, अथवा कस्यापि वर्गस्य तृतीयः वर्णः भवेत्, अथवा कस्यापि वर्गस्य चतुर्थः वर्णः भवेत्, अथवा कस्यापि वर्गस्य पञ्चमः वर्णः भवेत्, अथवा य र ल व इति एतेषु यः कोऽपि अन्तस्थः वर्णः भवेत्, अथवा ह इति वर्णः भवेत्। अतः पुनः अत्र इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति। यतः पुनः इति अव्ययम् अस्ति, विसर्गात् परे स्वरः अपि अस्ति। पुनर् अत्र इति भवति। मेलनेन पुनरत्र इति सन्धिः भवति। पुनोत्र तु अशुद्धं भवति। एवमेव प्रातः गच्छति इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति। यतः प्रातः इति अव्ययम् अस्ति। विसर्गात् परे कवर्गस्य तृतीयः वर्णः ग इत्यपि अस्ति। प्रातर् गच्छति इति भवति। मेलनेन प्रातर्गच्छति इति सन्धिः भवति। प्रातो गच्छति इति तु अशुद्धं भवति। प्रातः उदेति इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति। यतः प्रातः इति अव्ययम् अस्ति। विसर्गात् परे स्वरः अस्ति। प्रातर् उदेति इति भवति। मेलनेन प्रातरुदेति इति सन्धिः भवति। पुनः उपविशति इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति। यतः पुनः इति अव्ययम् अस्ति। विसर्गात् परे स्वरः अपि अस्ति। पुनर् उपविशति इति भवति। मेलनेन पुनरुपविशति इति सन्धिः भवति। पुनः आस्ते इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति। यतः पुनः इति अव्ययम् अस्ति। विसर्गात् परे स्वरः अपि अस्ति। पुनर् आस्ते इति भवति। संयोगेन पुनरास्ते इति सन्धिः भवति। प्रातः उत्तिष्ठति इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति। यतः प्रातः इति अव्ययम् अस्ति। विसर्गात् परे स्वरः अस्ति। प्रातर् उत्तिष्ठति इति भवति। संयोगेन प्रातरुत्तिष्ठति इति सन्धिः भवति। प्रातः वन्दनीयः इत्यत्र विसर्गस्य स्थाने ऋवर्णः भवति। यतः प्रातः इति अव्ययम् अस्ति। विसर्गात् परे अन्तस्थवर्णः व इति अस्ति। प्रातर् वन्दनीयः इति भवति। संयोगेन प्रातर्वन्दनीयः इति सन्धिः भवति। प्रथमतया विसर्गस्य स्थाने स भवति इति पठामः। ध्यानेन शृणुता। यदा विसर्गात् परे स त थ इति एतेषु कश्चन वर्णः भवति, तदा विसर्गस्य स्थाने स इति आगच्छति। यथा बालः तत्र इति उदाहरणे विसर्गात् परे त वर्णः अस्ति। अतः विसर्गस्य स्थाने सुवर्णः आगच्छति। बालस्तत्र इति सन्धिः भवति। अधुना अधोलिखितेषु उदाहरणेषु सन्धिं कुरुता। कृष्णः तदा अस्मिन् उदाहरणे अपि विसर्गात् परे त वर्णः अस्ति। अतः विसर्गस्य स्थाने स इति भवति।
कृष्णस्तदा इति सन्धिः भवति। गोपालः तथैव, अत्रापि विसर्गात् परे तवर्णः अस्ति, अतः विसर्गस्य स्थाने स इति भवति। गोपालस्तथैव इति सन्धिः भवति। भक्तः सेवते, विसर्गात् परे कः वर्णः अस्ति? अत्र विसर्गात् परे सवर्णः अस्ति, अतः विसर्गस्य स्थाने स इति भवति। भक्तः सेवते इति सन्धिः भवति। अधुना विसर्गस्य स्थाने श कदा भवति इति पश्यामः। ध्यानेन शृणुता। यदा विसर्गात् परे श, च, छ इति एतेषु कश्चन वर्णः भवति तदा विसर्गस्य स्थाने श इति भवति। यथा रामः च इति उदाहरणे विसर्गात् परे च वर्णः अस्ति, अतः विसर्गस्य स्थाने श वर्णः आगच्छति। रामश्च इति सन्धिः भवति। शावकः चलति, विसर्गात् परे कः वर्णः अस्ति? विसर्गात् परे च वर्णः अस्ति, तर्हि विसर्गस्य स्थाने कः वर्णः आगच्छति? श वर्णः आगच्छति। शावकश्चलति इति सन्धिः भवति। भक्तः चलति, विसर्गात् परे च वर्णः अस्ति, तर्हि विसर्गस्य स्थाने कः वर्णः आगच्छति? श वर्णः आगच्छति। भक्तश्चलति इति सन्धिः भवति। छात्रः छादयति, विसर्गात् परे कः वर्णः अस्ति? विसर्गात् परे छ वर्णः अस्ति, तर्हि विसर्गस्य स्थाने कः वर्णः आगच्छति? श वर्णः आगच्छति। छात्रश्छादयति इति सन्धिः भवति। भक्तः शोभते, विसर्गात् परे श वर्णः अस्ति, तर्हि विसर्गस्य स्थाने कः वर्णः आगच्छति? श वर्णः आगच्छति। भक्तः शोभते इति सन्धिः भवति। अधुना विसर्गस्य स्थाने श भवति इति पठामः। ध्यानेन शृणुता। यदा विसर्गात् परे श, ट, ठ इति एतेषु कश्चन वर्णः भवति तदा विसर्गस्य स्थाने श इति आगच्छति। यथा डयमानः टिट्टिभः इति उदाहरणे विसर्गात् परे ट वर्णः अस्ति, अतः विसर्गस्य स्थाने श वर्णः आगच्छति। डयमानश्टिट्टिभः इति सन्धिः भवति। धनुः टङ्कारः, विसर्गात् परे कः वर्णः अस्ति? विसर्गात् परे ट वर्णः अस्ति, तर्हि विसर्गस्य स्थाने कः वर्णः आगच्छति? श वर्णः आगच्छति। धनुष्टङ्कारः इति सन्धिः भवति। रूप्यकैः ठनठनायते, विसर्गात् परे ठ वर्णः अस्ति, तर्हि विसर्गस्य स्थाने कः वर्णः आगच्छति? श वर्णः आगच्छति। रूप्यकैष्ठनठनायते इति सन्धिः भवति। एवं प्रकारेण विसर्गस्य स्थाने कुत्र कुत्र स, श, ष इति एते वर्णाः भवन्ति इति ज्ञातव्यम्। अधुना मिश्रितानां प्रश्नानाम् उत्तराणि लिखामः। एतेन अस्माकं पठितस्य विषयस्य अभ्यासः भविष्यति। अधोलिखितेषु पद्येषु स्थूलपदानां सन्धिच्छेदं कुरुता। अर्थो हि कन्या परकीय एव। अस्मिन् पद्ये प्रथमः सन्धिः अर्थो हि इति अस्ति। अत्र कथं सन्धिच्छेदः भवति? अर्थः हि इति एवं सन्धिच्छेदः भवति। अत्र विसर्गात् परे ह वर्णः अस्ति, अतः विसर्गस्य स्थाने उ वर्णः भवति। अर्थ ओ
इत्यत्र अ उ स्थाने ओ भवति। अर्थो हि इति सन्धिः भवति। एषः सन्धिः विसर्गसन्धिः भवति। द्वितीयः सन्धिः परकीय एव इति भवति। अत्र कथं सन्धिच्छेदः भवति? परकीयः एव इति एवं सन्धिच्छेदः भवति। अत्र विसर्गात् परे ए इति स्वरः अस्ति, अतः विसर्गस्य लोपः भवति। परकीय एव इति सन्धिः भवति। द्वितीयं पद्यं पश्यत। अर्थस्य पुरुषो दासो दासस्त्वर्थी न कस्यचित् अतोऽर्थाय यते तैव सर्वदा यत्नमास्थितः। अस्मिन् श्लोके प्रथमः सन्धिः पुरुषो दासः इति अस्ति। अत्र पुरुषः दासः इति सन्धिच्छेदः भवति। अत्र विसर्गात् परे तवर्गस्य तृतीयः वर्णः द इति अस्ति, अतः विसर्गस्य स्थाने उवर्णः भवति। पुरुष उ इत्यत्र अ उ स्थाने ओ भवति। पुरुषो दासः इति सन्धिः भवति। एषः सन्धिः विसर्गसन्धिः भवति। एवमेव दासो दासः इति द्वितीयः सन्धिः अस्मिन् पद्ये अस्ति। अत्र दासः दासः इति एवं सन्धिच्छेदः भवति। अत्रापि विसर्गात् परे तवर्गस्य तृतीयः वर्णः द इति अस्ति, अतः विसर्गस्य स्थाने उवर्णः भवति। दास उ इत्यत्र अ उ स्थाने ओ भवति। दासो दासः इति सन्धिः भवति। एषः सन्धिः अपि विसर्गसन्धिः भवति। पद्ये तृतीयः सन्धिः दासस्तु इति अस्ति। अत्र दासः तु इति सन्धिच्छेदः भवति। यदि विसर्गात् परे स त थ इति एते वर्णाः भवन्ति तर्हि विसर्गस्य स्थाने सुवर्णः आगच्छति। दासः तु इत्यत्रापि विसर्गात् परे तुवर्णः अस्ति, अतः विसर्गस्य स्थाने सुवर्णः भवति। दासस्तु इति सन्धिः भवति। एषः सन्धिः अपि विसर्गसन्धिः भवति। पद्ये चतुर्थः सन्धिः त्वर्थी इति अस्ति। अत्र कथं सन्धिच्छेदः भवति? अत्र तु अर्थी इति सन्धिच्छेदः भवति। अत्र कः सन्धिः अस्ति इति स्मर्यते खलु? आम्, अत्र यण् सन्धिः अस्ति। एवं वा? कथम्? अत्र पूर्वपदस्य अन्तिमवर्णः उ इति अस्ति। उत्तरपदस्य पूर्ववर्णः अ इति अस्ति। यदा उवर्णात् परे अवर्णः भवति तदा उ स्थाने व इति वर्णः आगच्छति। त व अर्थी इति स्थितिः भवति। मेलनेन त्वर्थी इति सन्धिपदं भवति। पद्ये पञ्चमः सन्धिः अतोऽर्थाय इति अस्ति। अत्र कथं सन्धिच्छेदः भवति? अतः अर्थाय इति सन्धिच्छेदः भवति। अत्र विसर्गात् परे स्वरवर्णः अस्ति, अतः विसर्गस्य स्थाने ओवर्णः भवति। ओकारस्य अकारस्य च स्थाने ओकारं कुर्मः, अनन्तरम् अकारम् इति चिह्नरूपेण लिखामः। अतोऽर्थाय इति सन्धिः भवति। एषः सन्धिः विसर्गसन्धिः भवति। पद्ये षष्ठः सन्धिः यतेतैव इति अस्ति। अत्र कथं सन्धिच्छेदः भवति? अत्र यतेत एव इति सन्धिच्छेदः भवति। अत्र कः सन्धिः अस्ति इति स्मर्यते खलु? आम्, अत्र वृद्धिसन्धिः अस्ति। एवं वा? कथम्? अत्र
प्रथमपदस्य अन्तिमवर्णः अ इति अस्ति। द्वितीयपदस्य पूर्ववर्णः ए इति अस्ति। यदा अ वर्णात् परे ए वर्णः भवति तदा एतयोः अ ए वर्णयोः स्थाने ऐ इति वर्णः आगच्छति। यतेत् ऐ वा इति स्थितिः भवति। यतेतैव इति सन्धिपदं भवति। तृतीयं पद्यं पश्यत। प्राप्तव्यमर्थं लभते मनुष्यो देवोऽपि तं लङ्घयितुं न शक्तः। तस्मात् न शोचामि न विस्मयोमि यदस्मदीयं न हि तत्परेषाम्। अस्मिन् पद्ये प्रथमसन्धिः देवोऽपि इत्यत्र अस्ति। अत्र कथं सन्धिच्छेदः भवति? देवः अपि इति सन्धिच्छेदः भवति। अत्र विसर्गात् परे स्वरवर्णः अस्ति। अतः विसर्गस्य स्थाने ओ वर्णः भवति। ओकारस्य अकारस्य च स्थाने ओकारं कुर्मः। अनन्तरम् अकारम् इति चिह्नरूपेण लिखामः। देवोऽपि इति सन्धिः भवति। एषः सन्धिः विसर्गसन्धिः भवति। एवमेव अस्मिन् पद्ये विस्मयो मे इति द्वितीयः सन्धिः अस्ति। अत्र विस्मयः मे इति सन्धिच्छेदः भवति। अत्र विसर्गात् परे पवर्गस्य पञ्चमः वर्णः म इति अस्ति। अतः विसर्गस्य स्थाने उवर्णः भवति। विस्मय उ इत्यत्र अ उ स्थाने ओ भवति। विस्मयो मे इति सन्धिः भवति। एषः सन्धिः अपि विसर्गसन्धिः भवति। पद्ये तृतीयः सन्धिः यदस्मदीयम् इति अस्ति। अत्र यत् अस्मदीयम् इति सन्धिच्छेदः अस्ति। अत्र प्रथमस्य पदस्य त इति अन्तिमः वर्णः अस्ति। तस्मात् परे अ इति स्वरवर्णः अस्ति। यदा स्वरात् पूर्वं कस्यापि वर्गस्य प्रथमः वर्णः भवति तदा तस्य स्थाने तस्य एव वर्गस्य तृतीयः वर्णः आगच्छति। अतः अत्र त स्थाने द इति वर्णः आगच्छति। यद् अस्मदीयम् इति भवति। मेलनेन यदस्मदीयम् इति सन्धिपदं भवति। अत्र व्यञ्जनसन्धिः अस्ति। चतुर्थं वाक्यं पश्यत। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः। वाक्ये प्रथमसन्धिः आलस्यं हि इति अस्ति। अत्र आलस्यं हि इति सन्धिच्छेदः भवति। अत्र मु वर्णात् परे ह इति व्यञ्जनम् अस्ति। अतः म इति स्थाने अनुस्वारः भवति। आलस्यं हि इति व्यञ्जनसन्धिः भवति। वाक्ये द्वितीयः सन्धिः शरीरस्थो महान् इति अस्ति। अत्र शरीरस्थः महान् इति सन्धिच्छेदः भवति। अत्र विसर्गात् परे पवर्गस्य पञ्चमः वर्णः म इति अस्ति। अतः विसर्गस्य स्थाने उ वर्णः भवति। शरीरस्थ उ इत्यत्र अ उ स्थाने ओ भवति। शरीरस्थो महान् इति सन्धिः भवति। एषः सन्धिः विसर्गसन्धिः भवति। अधुना अधोलिखितेषु पदेषु सन्धिं कुरुत। बालः हसति इत्यत्र विसर्गस्य स्थाने उ भवति। यतः विसर्गात् परे ह इति ऊष्मवर्णः अस्ति। बाल उ इति गुणसन्धिः भवति। बालो हसति इति विसर्गसन्धिः भवति। बालाः हसन्ति इत्यत्रापि विसर्गस्य स्थाने उ भवति वा? न,
उ न भवति। किमर्थं न भवति? यतः अत्र विसर्गात् पूर्वम् अवर्णः नास्ति खलु। अत्र विसर्गात् पूर्वम् आवर्णः अस्ति। विसर्गात् परे ह इति ऊष्मवर्णः अस्ति। अतः विसर्गस्य लोपः भवति। बालाः सन्ति इति विसर्गसन्धिः भवति। मृगः धावति इत्यत्र विसर्गस्य स्थाने उ भवति। यतः विसर्गात् परे तवर्गस्य चतुर्थः वर्णः ध इति अस्ति। विसर्गात् पूर्वम् अवर्णः अपि अस्ति। मृगा ओ इति गुणसन्धिः भवति। मृगो धावति इति विसर्गसन्धिः भवति। मृगाः धावन्ति इत्यत्र विसर्गस्य स्थाने उ भवति वा? न, उ न भवति। किमर्थं न भवति? यतः अत्र विसर्गात् पूर्वम् अवर्णः नास्ति खलु। अत्र विसर्गात् पूर्वम् आवर्णः अस्ति। विसर्गात् परे तवर्गस्य चतुर्थः वर्णः ध इति अस्ति। अतः विसर्गस्य लोपः भवति। मृगा धावन्ति इति विसर्गसन्धिः भवति। सिंहः गर्जति इत्यत्र विसर्गस्य स्थाने उ भवति। यतः विसर्गात् परे कवर्गस्य तृतीयः वर्णः ग इति अस्ति। विसर्गात् पूर्वम् अवर्णः अपि अस्ति। सिंह ओ इति गुणसन्धिः भवति। सिंहो गर्जति इति विसर्गसन्धिः भवति। सिंहाः गर्जन्ति इत्यत्रापि विसर्गस्य स्थाने उ न भवति। किमर्थं न भवति? यतः अत्र विसर्गात् पूर्वम् अवर्णः नास्ति खलु। अत्र विसर्गात् पूर्वम् आवर्णः अस्ति। विसर्गात् परे कवर्गस्य तृतीयः वर्णः ग इति अस्ति। अतः विसर्गस्य लोपः भवति। सिंहा गर्जन्ति इति विसर्गसन्धिः भवति। वृक्षः वर्धते इत्यत्र विसर्गस्य स्थाने उ भवति। यतः विसर्गात् परे व इति वर्णः अस्ति। विसर्गात् पूर्वम् अवर्णः अपि अस्ति। वृक्ष ओ इति गुणसन्धिः भवति। वृक्षो वर्धते इति विसर्गसन्धिः भवति। वृक्षाः वर्धन्ते इत्यत्र विसर्गस्य स्थाने उ न भवति। किमर्थं न भवति? यतः अत्र विसर्गात् पूर्वम् अवर्णः नास्ति खलु। अत्र विसर्गात् पूर्वम् आवर्णः अस्ति। विसर्गात् परे व इति वर्णः अस्ति। अतः विसर्गस्य लोपः भवति। वृक्षा वर्धन्ते इति विसर्गसन्धिः भवति। पादपः फलति। विसर्गस्य स्थाने उवर्णः भवति वा? न भवति। कथम्? यतः अत्र विसर्गात् पूर्वम् अवर्णः तु अस्ति, परन्तु विसर्गात् परे न तु अकारः अस्ति, न च कस्यापि वर्गस्य तृतीयः वर्णः अस्ति, नापि कस्यचित् वर्गस्य चतुर्थः वर्णः अस्ति, न कस्यापि वर्गस्य पञ्चमः वर्णः अस्ति, न च य, र, ल, व, ह इति एते वर्णाः सन्ति। अत्र तु विसर्गात् परे पवर्गस्य द्वितीयः वर्णः फ इति अस्ति। अतः विसर्गस्य लोपः न भवति। पादपः फलति इति एवमेव भवति। पादपाः फलन्ति। अत्रापि विसर्गात् परे पवर्गस्य द्वितीयः वर्णः फ इति अस्ति। अतः विसर्गस्य लोपः न भवति। पादपाः फलन्ति इति एवमेव भवति। बालकः इच्छति। अत्र तु विसर्गस्य लोपः भवति, यतः विसर्गात् पूर्वम् अवर्णः अस्ति। विसर्गात् परे अकारभिन्नः इ इति स्वरः अपि अस्ति। बालक इच्छति इति सन्धिः भवति। बालकाः
इच्छन्ति अत्रापि विसर्गस्य लोपः भवति। यतः विसर्गात् पूर्वम् आवर्णः अस्ति। विसर्गात् परे इ इति स्वरः अपि अस्ति। बालका इच्छन्ति इति सन्धिः भवति। मृगः इति अत्र विसर्गस्य लोपः भवति। यतः विसर्गात् पूर्वम् अवर्णः अस्ति। विसर्गात् परे अकारभिन्नः इ इति स्वरः अपि अस्ति। मृग इति सन्धिः भवति। मृगाः इति अत्रापि विसर्गस्य लोपः भवति। यतः विसर्गात् पूर्वम् आवर्णः अस्ति। विसर्गात् परे इ इति स्वरः अपि अस्ति। मृगा इति सन्धिः भवति। एवं प्रकारेण वयं मिश्रितप्रश्नानाम् अभ्यासं कृतवन्तः। अस्मिन् भागे एतावत्पर्यन्तं वयं यत् यत् पठितवन्तः तत् एकवारं स्मरामः। वयं पठितवन्तः यत् विसर्गात् परे क अथवा ख इति वर्णद्वयं भवति चेत् तदा विसर्गस्य स्थाने परिवर्तनं न भवति। यथा कः कृन्तति इत्यत्र विसर्गात् परे क वर्णः अस्ति। अतः विसर्गस्य किमपि परिवर्तनं न भवति। कः कृन्तति इत्येव भवति। एवमेव शिशुः खेलति इत्यत्र विसर्गात् परे ख वर्णः अस्ति। अतः विसर्गस्य किमपि परिवर्तनं न भवति। अतः शिशुः खेलति इत्येव भवति। विसर्गात् परे प अथवा फ इति वर्णद्वयं भवति चेत् तदा विसर्गस्य स्थाने परिवर्तनं न भवति। यथा बालकः पठति इत्यत्र विसर्गात् परे पुवर्णः अस्ति। अतः विसर्गस्य किमपि परिवर्तनं न भवति। बालकः पठति इत्येव भवति। एवमेव तरुः फलति इत्यत्र विसर्गात् परे फ वर्णः अस्ति। अतः विसर्गस्य किमपि परिवर्तनं न भवति। अतः तरुः फलति इत्येव भवति। विसर्गात् परे यदा श च छ इति एते वर्णाः भवन्ति तदा विसर्गस्य स्थाने श वर्णः भवति। यथा हरिः चलति इत्यत्र विसर्गात् परे च वर्णः अस्ति। अतः विसर्गस्य स्थाने श वर्णः आगच्छति। हरिश्चलति इति सन्धिः भवति। एवमेव रामः शेते इति उदाहरणे विसर्गात् परे श वर्णः अस्ति। अतः विसर्गस्य स्थाने श वर्णः भवति। रामश्शेते इति विसर्गसन्धिः भवति। विसर्गात् परे यदा श ट ठ एते वर्णाः भवन्ति तदा विसर्गस्य स्थाने श वर्णः भवति। यथा कः टीकते इत्यत्र विसर्गात् परे ट वर्णः अस्ति। अतः विसर्गस्य स्थाने श वर्णः आगच्छति। कष्टीकते इति सन्धिः भवति। एवमेव गजः षष्ठः इति उदाहरणे विसर्गात् परे श वर्णः अस्ति। अतः विसर्गस्य स्थाने श वर्णः भवति। गजषष्ठः इति विसर्गसन्धिः भवति। विसर्गात् परे यदा स त थ इति एते वर्णाः भवन्ति तदा विसर्गस्य स्थाने स वर्णः भवति। यथा विभुः तरति इत्यत्र विसर्गात् परे त वर्णः अस्ति। अतः विसर्गस्य स्थाने स वर्णः आगच्छति। विभुस्तरति इति सन्धिः भवति। एवमेव समीरः सरति इति उदाहरणे विसर्गात् परे स वर्णः अस्ति। अतः विसर्गस्य स्थाने स वर्णः भवति। समीरः सरति इति
विसर्गसन्धिः भवति। यदा विसर्गात् पूर्वम् अवर्णः भवति, विसर्गात् परे अपि अवर्णः भवति, तदा विसर्गस्य स्थाने ओवर्णः आगच्छति। यथा बालः अवदत् इत्यत्र विसर्गात् पूर्वम् अवर्णः अस्ति, विसर्गात् परे अपि अवर्णः अस्ति, अतः विसर्गस्य स्थाने उवर्णः आगच्छति। बाल उ अवदत् इति भवति। मेलयित्वा बालो अवदत् इति भवति। ओकारस्य अकारस्य च स्थाने ओकारं कुर्मः, अनन्तरम् अकारम् इति चिह्नरूपेण लिखामः। बालो वदत् इति सन्धिः भवति। यदा विसर्गात् पूर्वम् अवर्णः भवति, विसर्गात् परे च अकारः न भवेत्, अन्ये सर्वे अपि स्वराः भवितुमर्हन्ति, तदा विसर्गस्य लोपः भवति। यथा बालः आगच्छत् इत्यत्र विसर्गात् पूर्वम् अकारः अस्ति, विसर्गात् परे अकारः अपि नास्ति, आकारः अस्ति, अतः विसर्गस्य लोपः भवति। बाल आगच्छत् इति सन्धिः भवति। यदा विसर्गात् पूर्वम् अवर्णः भवति, विसर्गात् परे च कस्यचित् वर्गस्य तृतीयः वर्णः अथवा चतुर्थः वर्णः अथवा पञ्चमः वर्णः अथवा य र ल व ह इति एते वर्णाः भवन्ति, तदा विसर्गस्य स्थाने ओवर्णः आगच्छति। यथा रामः गच्छति इत्यत्र विसर्गात् पूर्वम् अकारः अस्ति, विसर्गात् परे ग इति कवर्गस्य तृतीयः वर्णः अपि अस्ति, अतः विसर्गस्य स्थाने उवर्णः आगच्छति। राम उ गच्छति इति भवति। मेलयित्वा रामो गच्छति इति सन्धिः भवति। यदा विसर्गात् पूर्वम् आवर्णः भवति, विसर्गात् परे च यः कोऽपि स्वरः कस्यचित् वर्गस्य तृतीयः वर्णः अथवा चतुर्थः वर्णः अथवा पञ्चमः वर्णः अथवा य र ल व ह इति एते वर्णाः भवन्ति, तदा विसर्गस्य लोपः भवति। यथा छात्राः आगताः इत्यत्र विसर्गात् पूर्वम् आकारः अस्ति, विसर्गात् परे आ इति स्वरः अपि अस्ति, अतः विसर्गस्य लोपः भवति। छात्रा आगताः इति सन्धिः भवति। यदा विसर्गात् पूर्वम् अवर्णः आवर्णः च न भवति, अर्थात् आभिन्नः च यः कोऽपि स्वरः यदा विसर्गात् पूर्वं भवति, विसर्गात् परे च यः कोऽपि स्वरः कस्यचित् वर्गस्य तृतीयः वर्णः अथवा चतुर्थः वर्णः अथवा पञ्चमः वर्णः अथवा य र ल व ह इति एते वर्णाः भवन्ति, तदा विसर्गस्य स्थाने ऋवर्णः भवति। यथा शिशुः हसति इत्यत्र विसर्गात् पूर्वम् उकारः अस्ति, विसर्गात् परे ह इति वर्णः अपि अस्ति, अतः विसर्गस्य स्थाने ऋवर्णः भवति। शिशुर्हसति इति सन्धिः भवति। सः इति शब्दात् परे यदा ह्रस्वः अकारः भवति, तदा विसर्गस्य स्थाने ओवर्णः आगच्छति। यथा सः अहसत् इत्यत्र विसर्गात् परे अ इति ह्रस्व अकारः अस्ति, अतः विसर्गस्य स्थाने उवर्णः भवति। सो अहसत् इति भवति। ओकारस्य अकारस्य च स्थाने ओकारं कुर्मः,
अनन्तरम् अकारम् इति चिह्नरूपेण लिखामः। सोहसत् इति सन्धिः भवति। एषः इति शब्दात् परे यदा ह्रस्वः अकारः भवति तदा विसर्गस्य स्थाने ओ वर्णः आगच्छति। यथा एषः अक्रीडत् इत्यत्र विसर्गात् परे अ इति ह्रस्व अकारः अस्ति। अतः विसर्गस्य स्थाने उवर्णः भवति। एषो अक्रीडत् इति भवति। ओकारस्य अकारस्य च स्थाने ओकारं कुर्मः। अनन्तरम् अकारम् इति चिह्नरूपेण लिखामः। एषो क्रीडत् इति सन्धिः भवति। सः इति शब्दात् परे यदा अकारः न भवति परन्तु अन्यः यः कोऽपि वर्णः भवति तदा विसर्गस्य लोपः भवति। यथा सः वदति इत्यत्र विसर्गात् परे अभिन्नः वकारः अस्ति। अतः विसर्गस्य लोपः भवति। स वदति इति सन्धिः भवति। एषः इति शब्दात् परे यदा अकारः न भवति परन्तु अन्यः यः कोऽपि वर्णः भवति तदा विसर्गस्य लोपः भवति। यथा एषः आयाति इत्यत्र विसर्गात् परे अभिन्नः आकारः अस्ति। अतः विसर्गस्य लोपः भवति। एष आयाति इति सन्धिः भवति। मित्राणि, एवं प्रकारेण अत्र विसर्गसन्धिः समाप्तः भवति। भवन्तः एतेषां विषयाणाम् अभ्यासं कृत्वा विसर्गसन्धेः सम्यक्तया प्रयोगं कर्तुं शक्नुवन्ति इति अस्माकं विश्वासः अस्ति। अग्रिमपाठस्य अनुशिक्षणे पुनः मिलामः। धन्यवादः।